श्यामं दिवे त्रिपादुदय पुरुषः पादोहस्यः पवात्मनः ततो विश्वं व्यक्रामदु शासनांसनवेः तस्मात् विराट जायतः विराजो अधिपुरुषः तजातो अच्युतच्युतः पश्चाद्भुन्मदपुरः यत्पुरुषेण विशाः देवा यज्ञमदन्वत वसन्तोऽस्यासिराज्यं వంగండి బాగా सप्त सप्तपुताः देवाय यज्ञं तन्वानः अपत्यं पुरुषं वसं तं यज्ञं वर्षि प्रच्छन्द पुरुषं जातमुक्तः तेन देवाय जन्ता साज्यार्षे तस्माः जज्ञतः अजस्सामान् जिग्धरे चन्दायुष्माहादु तस्मात् जायन्तः तस्मात् जायन्तः एके च वयातः गावोर्जिज्ञस्माहादु तस्मात् जातजावयः तदापि कल्पयन्नो मुखस्य को बाहु कावूरपादा उच्यते ब्राह्मणो हसमुमासीदो बाहुराजन्यकृतः पुरदेशः पद्याकं शूद्रो जायतः चन्द्रमामनशो जातः चक्षो सूर्यो अजायतः मुखादिन्द्रस्याग्निं च प्राणाद्वायुरजायतः नाभ्या आसीदन्द्रशं श्रेष्ठोद्धं पद्यां द्विश्रोत्राहादु तदा लोकागं कल्पयन्नो वेदाहमेतं पुरुषमहन्तोः आदित्यवर्णं द्वारे सर्वान् रूपान् विरः नामानि पुत्रोऽजं दास्तेः అడిపోవాలి चक्रमेदान्तस्रः तमेमं विद्वानमुदे नान्यत् पन्दौति देयनाय प्रजापरिषत्ते गद्गन्तः अजायमानो बोधावजायते तस्य धीरावृत्तानिवनिम्ह मरीचिना नश्यन्तः यो देवेभ्यर्वतिः यो देवानां पूर्वो यो देवेभ्यो जातः नमो रचाय ब्राह्मणे तं ब्राह्मणं जनयन्तः देवाकृतप्रवन्नो यस्तैवं ब्राह्मणादु ईर्षते ऋषुब्धोः अहोरात्रे पार्श्वे नक्षत्रानिरुपम् अश्विनो व्याप्तोः इष्टं मनिषाण अमं मनिषाण सर्वं मनिषाण रावणीमहे गातं निघ्नाय गातं निघ्नमते दैवीः स्वस्तिरस्तुनः स्वस्तिर्मानुषेभ्यः वर्धं जगाद्वेषं शन्नो अस्त्रतेः किञ्चिदुष्पदे ॐ शां दिश्यां दिश्यां दिश्यान्तिः ॐ नमो भगवते रुद्राय ओम नमस्ते नमः नमस्ते अस्तु धर्मणे बाहुव्यामो देवः या ऐसु शिवतमाचो शिवासरव्या यावतर्त्या याते रुद्र शिवातनो रोगोरापापकाशिने तया नस्तन भाषन्तमया गिरिशं दवशाकसिः यामिशं गिरिशं तस्तेः विमर्शस्तवे शिवां गिरिमदां गुरुहांसे पुरुषं जगदो शिवेनोच्चात् पागिरिसात् शापदामसि यदा सुधु अद्य वोचति वक्ता प्रथमो दैवो विशुः अयिगुष्य सर्वाहं जम्पयन् सर्वाः क्षुयातु धान्यः असुयस्ताम्रतः ये क्षेमाग्निमेषमहे असव्यो वस्त्रपतिनेल ग्रीवो विलोहितः उतैनं गोपादिसन्धार्यः उतैनं विश्वाभूतानि सदुष्टो मृडियादिनः नमो अस्तुनेन ग्रीवाय सहस्राक्षाय मिरुषेः अदोये सदस्वानहं तेभ्यः कर्मः प्रवचनस्प्राप्तियोज्याम् आसतस्वपरातापगोपः अवदत्य दर्शकं सहसात्वे विशीरे शिल्याणमुखा शिवोऽनुसुम्ना भव विज्यन्दनु कपटिर्भविष्यल्योबानुभागमुतः अनेशन्नस्येष्वाभिः याते तयस्मानुक्षुभुजः नमस्ते अस्त्वायुधाय नमोभ्यः नमो बाहुभ्यः तुभे विमानस्वारे अस्मिन्निरेतं नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय द्रान्तकाय दृगाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मुच्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमो हिरण्यवाहवेभ्यो पशूनां पते नमो नमो पते नमो बबुलसाय व्याघ्रेणां पते नमो ककुबाय निषेनानां पते नमो चेर विवत्सरारण्यानां पते नमो सुकाशुज्योतिकाग्निर्जमुष्टां पते नमो स्मृत्य प्रकुण्डां पते नमः नमः व्याघ्रेभ्यः दुर्गाभ्यः शुभं मदीभ्यः नमो गुस्सेभ्यः वृषभदेभ्यः नमो रातेभ्यः वरद नमो गणेभ्यः नमो वीरविशुलभेभ्यः तष्टकाख्यः नमो तंबाय च भवाय च रुद्राय च नमः सर्वाय बुधे च नमो मुखाय च भीमाय च नमो अग्निर्गौरेवाय च नमो कुशेभ्यः केशेभ्यः नमः ताराय नमः संभवे च मयोपवेश नमः शंकराय च महेश्वराय च नमः शिवाय च शिवतराय च त्र्यम्बकं निजामहे सुगन्धं पुष्टिवर्धनं पूर्वार्ष्मिबन्धना वृक्षोर्मुक्ष्यं दाहादु एते सहस्रमयं पाशा वृक्षोर्मुक्षायं तवे तां निग्ध्यस्य मायान वजामहे मुच्चवे स्वाहा प्राणानां गन्धिशान्तः तेनान्योस्तां चन्द्रानुवेक्ष्वेञ्जात वेदो ममावः तां बहुजात वेदो लक्ष्मीमर्मगाम्रीः यस्यां विरण्यं चन्द्रां प्रभासां देवदुष्टामुदारां तां पद्मिनीं शरणमहम् आदित्यवर्णितंसो जातुषां तस्य बलां तन्तासुरस्या बाह्या उपैतमभासामलां देष्टां लक्ष्मीर्नास्याम्यम् अभूषत्वन्तः गन्धद्वारान्तरादर्शां दिपुषां घर्षिणेः ईश्वरेकं सर्वभूतानां श्रीः नाद्रामिकं सुर्णाम्यमाल्यं
सूर्यामृक्षुञ्जात वेदो मम सोदयाः ओम शां दे ओम लं नमस्ते गणपतये त्वमेव प्रत्यक्षाः अवधरात्ताः सर्वतोमां समन्तादु त्वं वान्मस्तं दिनः त्वं वान्सुमः त्वं सत्यहरे त्वं ब्रह्मा त्वं विष्णुं त्वं सूर्य त्वं ब्रह्मभूर्भुवस्वरं गणादिं पूर्वमुच्चार्य आयुर्भुजनत्येध नमो भ्रातपतये नमो गणपतये नमः परमपतये नमस्तेरं भूतराय एकदन्ताय विघ्नविनाशिने शिवसुताय स्यामि ओम शां ते ओम मदवता छन्दः माद्वेः न सन्तोषदे पद्वस्य मदमान् वनस्पतिर्मदमागम सूर्यः मा दीर्घावभवन्तः इति मधुस्नापयामि शुक्रमसि ज्योतिरसि तेजोसि देवचित्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः मयिमहो मयेशो मयीन्द्रं वीर्यं न शुक्रमसि ज्योतिरसि तेजोसि देवचित्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः मधुवता छन्दः माद्वेः न सन्तोषदे मध्वस्य मधुमान् वनस्पतिर्मधुमागम सूर्यः मा दीर्घावभवन्तः इति मधुस्नापयामि ओम शान्तिः ओम सहस्रशीर्षा पुरुषः सहस्राक्ष सहस्रवादु स भूमिं विश्वतो भूत्वा अत्यधिष्ठदशाङ्कुलं पुरुष एवेदकं सर्वः यद्भूतं यच्चपुनः ततो विश्वं व्यक्रामतु शासनानसनभिः तस्मात् विराट जायत विराजो अधिपुरुषः स जातो अचिरचिदा पश्चाद्ब्रह्मदपुरः तत्पुरुषेण विषाः देवा यज्ञमतन्वता असन्तोऽस्यासि राज्यमः ग्रहेष्म सप्तास्यासन् वशं तं निग्धं परिप्रक्षन्न पुरुषं दानुक्तः तेन देवाय जन्ता साध्यारक्षे तस्माः जज्ञासः अजस्सामान् जिग्धरे चन्दायुस्माहादु यदु तस्मादजायन्तः तस्मादस्वाजायन्तः एके च वयाततः गौर्दिक्ष्माहादु तस्माहाज्जातधावयः यत्पुरुषं वदतु हृदावे कल्पयन् मुखङ्कमस्य को बाहु काहूरोपादा उच्यते ब्राह्मणास्मु मासीतुः बाहुराजिन् कुतः पूर्वैस्यः पद्यागं शूद्र अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखारुद्रस्राग्निञ्च प्राणाद्वायुरजायत नाभ्यासीदन्त्यश्वं शेषोदं पद्यामुदिश्रोत्राहादु तदा लोकागं कल्पयन् मेदाहमेतं पुरुषं हन्तोऽहम् आदित्यवर्षपारे सर्वान् रूपान् गिरः नामानि कृत्वा गन्धास्तेः दाता वृत्ता दमदा जहार चक्रवर्गान्तस्त्रः तमेमन्त्रानमधुः नानिक्पन्दाविति देयनाय प्रजापशक्तः सन्दः अजायमानो बुधा विजायते तस्य धीरावर्चादिवरिं मरीचिनश्चितः यो देवेभ्यात्पदे यो देवानाहं पुरोहितः पूर्वयो देवेभ्यजातः नमो रचाय ब्राह्मणेः उचं ब्राह्मं जनयन्तः देवाय प्रपन्नो यस्तेवं ब्राह्मणादु एष लक्षोदोहरात्रे पार्श्वे नक्षत्रानिरूपमः अश्विनो व्याप्तोः कम्मनशाना तच्छम्यो रावणिभे गातं निघ्नाय गातं निघ्नवधे दैवीः स्वस्तिरस्त्रः दैविकायनाभिषेकः ओर्तं दिकालेषु दुष्पदे ओम शाग्रापयामि धूमाग्रापयामि धूपं वनस्पते दिवे गन्धे सुसिजं तवाग्ने सर्वदेवानां धूपोऽयं प्रतिगुप्यतां श्री दुर्गामल्लेश्वामिने नमः धूपमाग्रापयामि मोतरेण भर्गो देशमेति प्रचोदयात् दुर्गामल्लेश्वामिने नमः प्रातःकाल समय अवसरार्थं महानैवेद्यं चित्रानिवेदनप्रियासनगा नारिकेल सपान ओम प्राणाय नमः ओम अपानाय नमः ओम उदानाय नमः ओम समानाय नमः परब्रह्मणे नमः ताम्रो जुडम्मा ओम नमः शिवाय ओम नमः शिवाय शंभो शंकर शंभो शंकर शंभो शंकर शंभो शंकर हर हर महादेव शंभो शंकर ओम नमः शिवाय शंकर दादा
ఉండు అట్లా నుండి అట్లా నుండి మొన్న జరిగిన ఎన్నికల్లో తెలుగుదేశం పార్టీ జనసేన బీజేపీ కూటమి ఘన విజయం సాధించిన సందర్భంగా పాపా కాలనీలో మా సోదరి కొక్కిలిగడ్డ లక్ష్మీ ఆధ్వర్యంలో దుర్గా మల్లేశ్వర స్వామి టెంపుల్లో ఈరోజు 108 కొబ్బరికాయలతోటి కొట్టడం, తర్వాత అభిషేక్ కార్యక్రమం నిర్వహించడం చాలా సంతోషం. రాబోయే రోజుల్లో ఈ రాష్ట్ర ప్రజలకు చంద్రబాబు నాయుడు గారు, పవన్ కళ్యాణ్ గారి నాయకత్వంలో సుభిక్షమైన పరిపాలన అందించి ప్రజల మన్ననలు పొంది ఈ నిరంకుశ పాలన అంతమొందించిన ప్రజలందరికీ కూడా శుభాకాంక్షలు తెలియజేసుకుంటూ రాబోయే ప్రజాప్రభుత్వం ప్రజలకి మేలు జరిగే విధంగా ప్రభుత్వం పనిచేస్తుందని చెప్పి తెలియజేసుకుంటున్నాను. పాపా కాలనీ 3వ డివిజను శ్రీ దుర్గా మల్లికార్జున ఆలయం ఎప్పటి నుంచో అన్న ఫుల్ మెజార్టీతో గెలవాలని దామచలం జనార్దన్ గురించి 108 టెంకాయలు కొట్టించి పూజలు చేపిస్తున్నాం. పైన చంద్రబాబు నాయుడు, కింద ఇక్కడ దామచలం జనార్దన్ అన్న రావాలని మనస్ఫూర్తిగా కోరుకొని ఫుల్ మెజార్టీతో రావాలని మొక్కు తీర్చుకున్నాము. ఇలాగే కొనసాగాలని అన్న మంచి మెజార్టీతోటి ఎప్పటికీ బాగుండాలని కోరుకొని మంత్రిగా కూడా అవ్వాలి, మినిస్టర్ అవ్వాలి, అదే మా కోరిక. బాగా విజయంతో సాధించాలని చెప్పని మేము ఇక్కడ మొక్కు తీర్చుకున్నాం. అందరిని మన పార్టీ వాళ్ళని ఇక్కడ 3వ డివిజన్లో పాపా కాలనీలో అందరినీ మన పార్టీ వాళ్ళని మొత్తం అందరం కలిసి విజయంగా మేము 108 టెంకాయలు కొట్టి మొక్కు తీర్చుకున్నాం.